सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। सत्कार मान पूजार्थं तपः दम्भेन च एव यत् क्रियते तत् इह प्रोक्तं राजसं चलम् अध्रुवम्। सत्कारमानपूजार्थं सत्कारमानपूजार्थं तपोदम्भेन चैव यत् तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम् राजसञ्चलमध्रुवम्। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम्। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम्। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम्।